Listen only mode. नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे त्रयोविंशः पाठः। एप्रिल् मासस्य 6 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। कृदन्तेषु भावनायाः प्रतीतिविषये अधीतं गतवर्गे। तत्र भावकृदन्तेषु घयादिप्रत्ययान्तेषु धातुना साध्यरूपेण क्रिया बोध्यते, घयादिप्रत्ययैश्च सिद्धरूपेण क्रिया प्रतीयते इति सिद्धान्तः। अत एव कारिकाद्वयम् अस्मिन् विषये भट्टोजिदीक्षितैः प्रस्तूयते। आख्यातशब्दे भागाभ्यां साध्यसाधनरूपतः प्रकल्पिता यथाशास्त्रे सघन्यादिष्वपि क्रमः। यथा बहुदिगन्तस्थले पचति भवति पश्यमृगो धावति इत्यादिषु भागाभ्यां नाम तिङन्तद्वयेन साध्यसाधनरूपता, एकेन तिङन्तेन साध्यरूपा क्रिया अपरेण च साधनरूपा बोध्यते। एवं घयादिष्वपि साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना, सिद्धभावस्तु यस्य तस्याः स घन्यादिनिबन्धनः। घन्यादिप्रत्ययैः सिद्धावस्थामापन्नः भावः नाम क्रिया बोध्यते, धातुना तु साध्यरूपेणैव क्रिया बोध्यते इत्युक्तम्। अत एव स्तोकं पाकः स्तोकः पाकः इति द्विविधोऽपि प्रयोगः उपपद्यते। यत्र धात्वर्थफलेन स्तोकपदार्थस्य अन्वयः साध्यावस्थया विवक्षितं फलं तदा क्रियाविशेषणानां कर्मत्वं क्लीबता इत्यनेन कर्मत्वं भवति फलाश्रयस्य, तथैव नपुंसकलिङ्गत्वं भवति स्तोकं पाकः इति प्रयोगः। यत्र तु घन्यर्थफलेन सिद्धफलेन अन्वयः तत्र घयन्तेन समानाधिकरण्यम् अस्ति इत्यतः पुंस्त्वं भवति, प्रथमा विभक्तिश्च भवति। एवं स्तोकः पाकः स्तोकं पाकः इति द्विविधोऽपि प्रयोगः उपपद्यते इति प्रतिपादितम्। नैयायिकैः घयादिप्रत्ययाः निरर्थकाः प्रयोगसाधुतामात्रप्रयोजकाः इत्युच्यते, तदपि निराकृतम्। अत एव कृदभिहितः भावः इति भाष्यकारेण उक्ते घञ् प्रत्ययेन यः भावः व्यापारः उच्यते, नाम घञ् प्रत्ययस्य वाच्यार्थः एतादृशः द्रव्यावस्थामापन्नः सिद्धः व्यापारः इति भाष्यकार आशयः अपि वर्णितः। ततः कारिकाद्वयं यत्र क्रियान्वयित्वे सत्येव साधुत्वं भवति, नाम अष्टौ कार्याणि पाणिनिना विहितानि क्रियायोगे एव साधुत्वं प्राप्नुवन्ति इति। संबोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकार निष्पन्नमसमस्तनञ् तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम्। क्रियया अन्वये सत्येव एतेषां साधुत्वं भवति इति प्रतिपादयति। संबोधनान्तं कृत्वोऽर्थाः कारकं प्रथमः वतिः धातुसम्बन्धाधिकार निष्पन्नम् असमस्तनञ् यस्य च भावेन भावलक्षणं षष्ठी चानादरे इत्येवम् अष्टौ कार्याणि अधुना विमृश्यन्ते। तत्र प्रथमस्य दर्शनं गतवर्गे कृतवन्तः। सम्बोधनान्तं पदं भवति देवदत्त एहि इति। तत्र क्रियायाम् एव अन्वयः इति सिद्धान्तः। यद्यपि साक्षात् क्रियायां कारकत्वेन अन्वयः न भवति, यतोहि यथा देवदत्त अहं गच्छामि इति पृष्टे तत्र देवदत्तस्य गमनक्रियायां साक्षादन्वयः नास्ति, तथापि व्यधिकरणेन वा अन्वयः भवत्येव। अत एव निघातस्य सम्भवः। आमन्त्रितस्य च इत्यनेन आमन्त्रितं नाम प्रथमा सम्बोधनप्रथमायाः
रूपाणाम् आमन्त्रितम् इति संज्ञा अतिङन्तात् परस्य अथवा पदात् परस्य अपादादेः आमन्त्रितस्य निघातः नाम अनुदात्तस्वरः विहितः समानवाक्ये निघातयुष्मदस्मदादेशाः इति सामान्यः नियमः सर्वत्र यत्र यत्र निघातः विधीयते तत्र तत्र समानवाक्यत्वम् अपेक्ष्यते इति नियमः अस्ति यदि क्रियायाम् अन्वयः नास्ति तर्हि एकवाक्यता न सम्भवति इत्यतः क्रियान्वयः अस्त्येव सम्बोधनान्तस्यापि इति सिद्धान्तः अनेकतिङन्तस्थले अपि यथा पचति भवति देवदत्त इत्युक्ते अपि तत्रापि एकवाक्यता अस्ति सर्वेषां रीत्या सूत्रकाररीत्या किं प्रमाणम् अनेकतिङन्तस्थले एकवाक्यतायाः इति चेत् तिङतिङः इति सूत्रे अतिङ्ग्रहणम् एव ज्ञापकम् यतोहि यदि तिङन्तात् परस्य तिङन्तस्य प्राप्तिरेव नास्ति तर्हि निषेधः न कर्तव्यः प्राप्तिपूर्वको हि निषेधः कथं प्राप्तिः नास्ति समानवाक्यत्वं नास्ति किल यदि तिङन्तद्वयस्थले पचति इति पृथक् वाक्यं भवति इति पृथक् वाक्यं तर्हि समानवाक्यत्वाभावेनैव तिङन्तात् परस्य तिङन्तस्य निघातस्य अप्राप्तिः तथा सति पुनः अतिङः इति निषेधः न वक्तव्यः उक्तः एव ज्ञापयति तिङन्तात् परस्य तिङन्तस्यापि निघातसम्भवः अस्ति अर्थात् एकवाक्यता सम्भवति एकं तिङन्तं विशेषणम् अपरं च विशेष्यं यत्र भवति तत्र समानवाक्यता सम्भवति इति सूत्रकाररीत्या एकवाक्यतायाः सत्वं प्रतिपादितम् भाष्यकारेण तु कण्ठरवेणैव उच्यते यथा पचति भवति इत्यत्र पचादयः क्रियाः पचति क्रिया भवति क्रियायाः कर्त्र्यः इति कर्त्री इत्येवं पुनः पश्यमृगो धावति इत्यत्रापि एकवाक्यता भाष्यकारेण स्पष्टमेव उच्यते आर्तिककारस्तु एकतिङ्वाक्यम् इति वदति किन्तु वस्तुतः तस्य अभिप्रायोऽपि एकतिङन्तयुक्तं वाक्यम् इत्यर्थः न अपि तु एकतिङन्तविशेष्यकं वाक्यं यस्मिन् वाक्ये एकं तिङन्तं विशेष्यं प्रधानं भवति तद्वाक्यम् इत्यर्थः इत्यपि प्रतिपादितम् एवञ्च सम्बोधनान्तम् इत्यंशः दृष्टः अग्रिमान् अंशान् पश्यामः कृत्वोऽर्थाः इत्युच्यते कृत्वोऽर्थाः संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच इति क्रियायोगे तत्साधुत्वोक्तेः क्रियायाः अभ्यावृत्तिः पुनः पुनर्जन्म तस्मिन् द्योत्ये इति तदर्थात् कृत्वोऽर्थाः इति त्रयः प्रत्ययाः सन्ति तद्धितप्रत्ययाः संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इति तेषु प्रथमः प्रत्ययः कृत्वसुच् इति प्रत्ययः कृत्वोऽर्थाः कृत्वस् अर्थः येषां ते कृत्वोऽर्थाः कृत्वसुच् प्रत्ययः अस्ति तस्मिन्नेव प्रत्ययस्य अर्थे तस्मिन्नेव अर्थे अन्यौ द्वौ प्रत्ययौ स्तः एते त्रयः मिलित्वा कृत्वोऽर्थाः इति उच्यन्ते आदौ तान् प्रत्ययान् पश्यामः संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इति प्रथमं सूत्रं क्रियायाः अभ्यावृत्तौ अभ्यावृत्तिः नाम पुनः पुनर्जन्म पुनः पुनः रिपिटिशन ऑफ एन एक्शन इत्यर्थे संख्याशब्दात् संख्यावाचकात् शब्दात् स्वार्थे कृत्वसुच् प्रत्ययः भवति इति सूत्रार्थः उदाहरणमस्ति पञ्चकृत्वः भुङ्क्ते पञ्चवारम् इति न अत्र पञ्चकृत्वः भुङ्क्ते इति उदाहरणं नाम पञ्चवारम् इत्यर्थः सो ही ईट्स् 5 times पञ्चकृत्वः भुङ्क्ते तत्र कृत्वः इति कृत्वसुच् इति प्रत्ययः किं बोधयति क्रियायाः अभ्यावृत्तिं पुनः पुनः प्रवृत्तिं सैव भोजनक्रिया पुनः पुनः पञ्चवारं प्रवर्तते इत्यर्थे कृत्वसुच् प्रत्ययः पञ्चकृत्वः भुङ्क्ते सप्तकृत्वः दशकृत्वः इत्यादि दशकृत्वः पठति सो ही रीड्स् 10 times इत्यर्थे अयं प्रत्ययः भवति अग्रिमं सूत्रमस्ति द्वित्रिचतुर्भ्यः सुच् तस्मिन्नेव अर्थे संख्यायाः क्रियाभ्यावृत्तिगणने द्वि त्रि चतुर् इत्येतेभ्यः पदेभ्यः कृत्वसुचं बाधित्वा
सुच् इति प्रत्ययः विधीयते। द्विः द्विः भुङ्क्ते द्वि इति प्रातिपदिकं स् इति सकारः प्रत्ययः द्विस् इति इदानीं प्रातिपदिकं द्विस् इत्यस्य द्विवारम् इत्यर्थः। द्विः भुङ्क्ते त्रिः गच्छति चतुः पठति इति। सो इट् मीन्स् ट्वैस् त्रैस् इति पदानां पदयोः यः अर्थः स एव अर्थः द्विः त्रिः। द्वे इत्युक्ते टु, द्विः इत्युक्ते ट्वैस् टु टैम्स् इत्यर्थः। एवं त्रीणि अथवा त्रयः तिस्रः इत्युक्ते त्रि संख्या, त्रिः इत्युक्ते तु त्री टैम्स् अथवा त्रैस् इत्यर्थः। एवं द्वित्रिचतुर्भ्यः सुच् द्विः त्रिः चतुः इति रूपाणि। एकस्य सकृच्च एकशब्दस्य तु सकृत् इति आदेशः विधीयते। अतः सकृत् इत्युक्ते एकवारम् इत्यर्थः। सकृत् पठति सकृत् गच्छति नाम एकवारं गच्छति इत्यर्थः। विभाषा बहोर्धा अविप्रकृष्टकाले इति अग्रिमं सूत्रं। बहु इति शब्दात् धा इति प्रत्ययः विधीयते विकल्पेन। अविप्रकृष्टकाले मेनी टाइम्स इत्यर्थे अयं प्रत्ययः। बहुधा दिवसस्य भुङ्क्ते he eats many times in a single day. Okay, so बहुधा बहुकृत्वः इति उभयमपि भवति विभाषा इति उक्तत्वात्। एवञ्च कृत्वसुच् सुच् धा इति त्रयः प्रत्ययाः कृत्वोर्थाः इति उच्यन्ते। कृत्वसुच् प्रत्ययः सर्वेभ्यः संख्यावाचिभ्यः विधीयते। सुच् प्रत्ययः द्वि त्रि चतुर् एक इति चतुर्णां सुच् इति प्रत्ययः। धा प्रत्ययस्तु बहु शब्दस्य विकल्पेन। एते त्रयः प्रत्ययाः कृत्वोर्थाः इति उच्यन्ते। एतेषु सर्वेषु क्रियाभ्यावृत्तिगणने इति अनुवृत्तिः अस्ति। क्रियायाः अभ्यावृत्तिः नाम पुनः पुनः जन्म। रिपिटिशन ऑफ क्रिया enables the addition of this pratyaya. अतः क्रियायां सत्यां क्रियायोगे एव अस्य प्रत्ययस्य साधुत्वं भवति। पंचकृत्वः इति प्रयुक्ते किं करोति इति। So you cannot say पंचकृत्वः पुस्तकानि, you cannot say पंचपुस्तकानि। पंचकृत्वः पठति इति क्रियया एव अन्वयः अपेक्ष्यते। एवं क्रियायोगे एव कृत्वोर्थानां साधुत्वं भवति। कृत्वोर्थाः संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इति क्रियायोगे तत्साधुत्वोक्तेः। क्रियायाः अभ्यावृत्तिः पुनः पुनर्जन्म तस्मिन् द्योत्ये इति तदर्थात्। कारकं तृतीयमस्ति कारकं। संबोधनान्तं कृत्वोर्थाः कारकं। कारकम् इति तु स्पष्टं। कारके इत्यधिकृत्य तेषां व्युत्पादनात्। कारके इति सूत्रम् अष्टमाध्याये चतुर्थपादे त्रयोविंशं सूत्रम्। अधिकारः कारकसंज्ञा अधिक्रियते। अग्रे अपादानादारभ्य कारके ध्रुवमपाये अपादानम् इत्यादि आरभ्य स्वतन्त्रः कर्ता तत्प्रयोजको हेतुश्च इति कर्तृसंज्ञापर्यन्तमपि कारके इति अधिक्रियते। कारके इति अधिकृत्य तेषां व्युत्पादनात्। कारकशब्दो हि क्रियापरः। कारकम् इत्युक्ते किं? करोति कर्तृकर्मादिव्यपदेशान् इति व्युत्पत्तेः करोति इति कारकम्। अतः तत्र क्रियायाः सत्ता सर्वत्र अधिक्रियते। तथा च अग्रिमेषु अपादानादि संज्ञाविधिषु क्रियार्थक कारकशब्दानुवृत्त्या क्रियान्वयिनामेव संज्ञा इति भाष्ये स्पष्टम्। सर्वत्र अपादानं ध्रुवम् अपाये अपादानम् इत्युच्यते। अपाये सति यद्ध्रुवं तत् कारकम् अपादानं स्यात्। अतः कारकं नाम क्रियायाः योगः। यत् क्रियान्वयी भवति तदेव कारकं। क्रियाजनकं कारकम् अथवा क्रियान्वयी कारकम् इत्येव कारकस्य लक्षणम्। अतः सर्वेषु कारकेषु क्रियान्वयित्वम् अपेक्ष्यत एव। अत एव काशिकायामपि उच्यते कारकं हेतुः इति अनर्थान्तरम्। कस्य हेतुः? क्रियायाः। क्रियां जनयति अथवा क्रियया अन्वेति यत् तदेव कारकम् इत्युच्यते।
अतः कारकाणां क्रियान्वयित्वं स्पष्टमेव। संबोधनान्तं कृत्वोऽर्थाः कारकं प्रथमो वतिः। वति इति पुनः तद्धितप्रत्ययः, तत्र प्रत्ययद्वयमस्ति। प्रथमः वतिः, तेन तुल्यं क्रिया चेद् वतिः इति विहितः। तत्र यत्तुल्यं सा क्रिया चेद् इत्युक्तत्वात्। तेन तुल्यं क्रिया चेद् वतिः इति सूत्रम्। तेन तुल्यं नाम तृतीया समर्थेन तुल्यं, सो इक्वल टू समथिंग इत्यर्थे वति प्रत्ययः भवति। तत्र तुल्यः यः अंशः सा क्रिया चेत्, तृतीया समर्थेन तुल्यार्थे वति प्रत्ययः भवति। यत्तुल्यं सा क्रिया चेत्, so if you are talking about equality in or similarity in action, then you have the pratyaya called vati. For example, brahmanavat adhite, he studies like a brahmin. Tatra brahmanavat ityukte brahmanena tulyam ityarthah, so similar to a brahmin. So atra samyamshah kaha, adhyayana kriya eva samyamshah. So what is similar between whoever and the brahmana is the kriya, adhyayana kriya. अतः तदैव ब्राह्मणवत् इति प्रयोगः। गुणतौल्ये न भवति इत्यपि प्रतिपादितं। यथा पुत्रेण तुल्यः स्थूलः, he is fat like the sun इत्युक्ते पुत्रवत् इति प्रयोगः न भवति। क्रियायाः तौल्ये एव वति प्रत्ययः। तेन तुल्यं क्रिया चेद् वतिः इति स्पष्टं सूत्रकारेण उक्तत्वात् क्रियया योगे एव अयं वति प्रत्ययः विधीयते। अयं प्रथमः वतिः। द्वितीयोऽपि वतिः अस्ति, अग्रे उच्यते तत्र तस्येव इति। तत्र तु भिन्नः प्रसङ्गः, तत्र क्रियायोगः नापेक्ष्यते। मथुरायाम् इव मथुरावत् सृघ्ने प्राकारः। सो अ प्राकार in Srughna, Srughna is a country, Mathura is another country, Deshah. Srughnaha Deshah, Mathura api Deshah. Mathuravat Srughne Prakaraha. So a compound in Srughna is like Mathura. Is the compound like Mathura? No, the compound in Srughna is similar to that Prakara which is in Mathura. So it is the Prakara itself cannot be similar to Mathura. Prakara is a compound and Mathura is a city. You cannot compare two different things. Okay. So what does it mean? Mathuravat Srughne Prakaraha means Mathurayam yatha Prakaraha tatha Srughne Prakaraha ityarthaha. Tatra तत्र इव, तत्र यथा भवति तथा अत्र अस्ति इत्यर्थे वति प्रत्ययः अस्ति। पुनः तस्य इव, चैत्रवद् मैत्रस्य गावः. So the cows of Maitra are like Chaitra. How can cows be like Chaitra? इत्युक्ते चैत्रस्य गावः यथा तथा मैत्रस्य गावः इति अभिप्रायः। तस्य इव, तत्र इव, tasya iva. So in one case the similarity is to the location, in the other case the similarity is to the possessor, Swami. So tatra is the location, similarity in adhikarana, and tasya is the similarity in the Swami, whoever possesses it. Ataha chaitravan maitrasya gavaha ityapi prayogaha. Atra kriyanvayah nasti, because the anvaya is either with the adhikarana or with the षष्ठी द संबंधी. क्रियान्वयस्तु प्रथमो वतिः, अतः एव प्रथमः वतिः. So as you can see, this is the first vati, 51114. So 116 is the second one. So प्रथमः वतिः क्रियया अन्वये एव साधुः, तेन तुल्यं क्रिया चेद् वतिः इति उक्तत्वात्. एवं संबोधनान्तं कृत्वोर्थाः कारकं प्रथमो वतिः धातु संबंधाधिकार निष्पन्नम. धातु संबंधे प्रत्ययाः इति सूत्रमस्ति. एतस्य अवगमनार्थम् एकं प्रयोगाः द्रष्टव्याः. अत्र अत्र अन्ते प्रयोगद्वयम् अस्ति, तत् पश्यन्तु. वसन्ददर्श इति एकः प्रयोगः.
मथुरायां वसन् समागतं नारदं ददर्श इति किमपि अस्ति। वसन् ददर्श इति प्रयोगः। सोमयाज्यस्य पुत्रो भविता इति द्वितीयः प्रयोगः। कः क्लेशः एतेषु प्रयोगेषु इति चेत् ददर्श इत्यस्ति। ददर्श इति लिट् लकारः। लिट् लकारः भूतकाले विधीयते। परोक्षे भूते अनद्यतने लिट् लकारः। वसन् इति तु शत्रुप्रत्ययान्तः। शत्रुप्रत्ययः लटशत्रुशान च प्रथमा समानाधिकरणे इत्यनेन लट् लकारस्य स्थाने शत्रुप्रत्ययः आदेशत्वेन विधीयते। लट् लकारश्च वर्तमाने लट् इत्यनेन वर्तमानकाले विधीयते। एवञ्च वसन् इत्यत्र वर्तमानकालिकः शत्रुप्रत्ययः। ददर्श इत्यत्र भूतकालिकः लिट् लकारः। कालः कः? So which kala are we talking about? Are we talking about vartamana or are we talking about the bhuta? Uttaram kim? In Vasan Dadarsha, what is the kala we are talking about? So there is one pratyaya which is given in the vartamana kala. There is another pratyaya which is given in the bhuta kala. Kasya kalasya vivaksha atra bhavati? Vasan Dadarsha. श्रीकृष्णः मथुरायां वसन् नारदं ददर्श इति प्रयोगः। सत्यं भूतकालस्यैव विवक्षा अस्ति. So even though we are talking about the vasan is in vartamana, a pratyaya in vartamana, the kala we are talking is about the bhuta kala and not vartamana kala. Idanim vasati ityarthah na. Yasmin kale drishtavan tada tasya vasasya vartamanatvam asid iti. Ayameva dhatu sambandhe pratyayaha iti uच्यते. Dhatvarthanam sambandhe yatra kale pratyayaha uktaha tato anyatrapi syuhu iti sutrarthah. यदा धात्वर्थेन नाम क्रियया सम्बन्धः भवति तदा यत्र काले प्रत्ययाः उक्ताः यथा वर्तमानकाले उक्तः शत्रुप्रत्ययः तस्य केन अन्वयः ददर्श इति दर्शनक्रियया अन्वयः धात्वर्थसम्बन्धे सति यस्मिन् काले नाम वर्तमानकाले उक्तः शत्रुप्रत्ययः ततः अन्यत्रापि स्युः नाम भूतकालेऽपि भवति। तिङ्वाच्य क्रियायाः प्राधान्यात्, since the kriya told by the tinganta is pradhana, tadanurodhena gunabhuta kriya वाचिभ्यः प्रत्ययाः भवन्ति। अतः यद्यपि अत्र शत्रु प्रत्ययः अस्ति सः अपि भूतकाले एव. So when we are talking about this kriya, both the darshana kriya and the vasa kriya are in the bhutakala. Okay, अतः भूतकाले एव सः शत्रु प्रत्ययः अस्ति. यस्य तिङ्वाच्य क्रियायाः अत्र प्राधान्यात्, अत्र धातु सम्बन्धे प्रत्ययाः इत्यनेन तस्य प्रयोगः समर्थ्यते. अतः अत्र क्रिया सम्बन्धे सत्येव वसन् इति शत्रु प्रत्ययः वक्तुं शक्यः. भूतकालार्थे शत्रु प्रत्ययः क्रिया सम्बन्धे सत्येव वक्तुं शक्यः. एवमेव अयं प्रयोगः. अस्य पुत्रः सोमयाजी भविता. His son will become a Somayajin. But who is a Somayaji? Somena Ishtavan. He who has already performed a Somayaga is called Somayaji. So the word Somayajin itself implies that the Somayaga has already happened, that it is in the Bhutakala. Sutrameva tatha asti Somena Ishtavan iti Bhutakalarthe eva ayam pratyayah. So Somayaji means that the Somayaga has already happened. But Putraha Bhavita, his son is yet to be in the future. Lut Lakaraha Agre Bhavishyati. Asya Putraha eva na jataha. और यद्यपि पुत्रः जातः सः एतावता सोमयागं न कृतवान्. अस्य पुत्रः अग्रे सोमयागं करिष्यति इत्यर्थः. किन्तु सोमयाजी इत्यत्र प्रत्ययः भूतकालिकः, भविता इत्यत्र प्रत्ययः भविष्यत्कालिकः. कथं समाधानम् इति चेत् अत्र भविता इति भविष्यतः एव प्राधान्यं, भविष्यत्काले एव अयम् इनि प्रत्ययः अपि. यद्यपि भूतकाले विधीयते
अस्मिन् प्रयोगे धातुसम्बन्धे क्रियायाः सम्बन्धः अस्ति इत्यतः तस्याः क्रियायाः प्रधानक्रियायाः यः कालः तस्मिन्नेव काले अयं प्रत्ययः अपि विधीयते। एवं धातुसम्बन्धाधिकारे धातुसम्बन्धे प्रत्ययाः इति अधिकृत्य ये प्रत्ययाः विधीयन्ते ते प्रत्ययाः अन्यस्मिन् काले. So when there is dhatu sambandha, so the dhatu sambandha here is the sambandha with the kriya ityarthah. So evam sambodhanantam kritvorthaah karakam prathamovatihi dhatu sambandhadhikara nishpannam. There's a question here, both sun and tibadayah are pratyayah. Here sun is not a pratyaya, the shatru, the an part of it, vasat iti pratipadikam, that if you are generally talking about it, yes, sun is a pratyaya and tibadayah are pratyayah. But in this particular case, there is no sun. Okay. So I didn't know the context of the question. So yes. So here it is the shatru pratyaya in one case and the ini pratyaya in the other case. Somaya jinn, it's an akaranta. So it is those pratyayas, though the shatru pratyaya is usually in the present tense and the ini is given in the past tense, because of the dhatu sambandha, because of their association with another kriya, these pratyayas indicate a different kala than their usual one. So the Vartamana Kalika Shatra Pratyaya indicates a Bhuta Kala. I mean, the Vasa is also Bhuta here, Atita Kriya, Atita Vasa Kriya. And similarly here the Yajna Kriya is Bhavishyat Kalika Yajna Kriya, not Atita Kalika. Okay. So the Dhatu Sambandhadhikara Pratyayas, so all those get their sadhutva only when they are associated with another Kriya. Asamasta nanya ityuchyate. Samasa ayogyah prasajya pratishedhiyah nanya ityarthah. So with regard to nanya, there are two kinds of pratishedha. When we are using na or pratishedha, there are two kinds. Pratishedha dvividha. Paryudasaha prasajya pratishedha iti. So kaschana shlokah vidyate. Paryudasassa vijñeyo yatrottara padena nai. Prasajya pratishedhastu kriyaya saha yatra nany iti. Yatra uttarapadena saha nai bhavati. Yatha na dharmaha adharmaha, na satyam asatyam ityadi. Saha paryudasaha ityuchyate. Prasajya pratishedhastu kriyaya saha yatra nai. Yatra tu kriyayaha nishedhaha kriyate. Saha prasajya pratishedhaha ityuchyate. यथा असत्यं वदति इत्यस्ति तत्र न सत्यम् असत्यम् इति उत्तरपदेन नै भवति सः पर्युदासः इत्युच्यते सत्यभिन्नं किञ्चित् वदति तेन यद् सः यद् वदति तत् सत्यं न इति अन्वयः उत्तरपदेन नै न सत्यम् असत्यम् असत्यं वदति यत्र तु सत्यं न वदति इत्युक्ते he does not speak the truth. Does he speak anything at all? Then ekam kshanam, just one moment please. पश्यामः पर्युदासे विधेः प्राधान्यम् इत्युच्यते यत्र पर्युदासः क्रियते नाम उत्तरपदेन नयः अन्वयः तत्र विधेः प्राधान्यम् इत्युच्यते
कः अर्थः अब्राह्मणः आगच्छति इति प्रयोगः किमस्ति अब्राह्मणः नाम ब्राह्मणभिन्नः इत्यर्थः ब्राह्मणभिन्नकर्तृकम् आगमनम् इत्युक्ते कस्य प्राधान्यम् आगमनस्यैव प्राधान्यम् यः आगच्छति सः ब्राह्मणः न अन्यः कश्चित् किन्तु आगमनस्यैव प्राधान्यम् अतः यत्र पर्युदासः क्रियते तत्र विधेः प्राधान्यम् ब्राह्मणभिन्नकर्तृकम् आगमनम् एवम् असत्यं वदति इत्युक्ते सत्यभिन्न कर्मकं वचनम् इत्यर्थः so he is speaking something though the vachana is more important than the fact that it is not satya okay vidhehe pradhanyam bhavati prasajya pratishedhe tu nishedhasya pradhanyam yatha brahmanaha nagacchati so prayoga dvayam pashyatu abrahmanaha agacchati iti prayogah तत्र ब्राह्मण भिन्न कर्तृकम् आगमनम् इत्यर्थः ब्राह्मणः न आगच्छति इति क्रियया सह यत्र नै सः प्रसज्य प्रतिषेधः तत्र निषेधस्यैव प्राधान्यम् ब्राह्मण कर्तृकं यद् आगमनं तस्यैव अभावः so there is abhava the nayartha here is the abhava so ब्राह्मण कर्तृकस्य आगमनस्य अभावः so there is no coming आगमनमेव नास्ति इत्यर्थः क्रियायाः प्रतिषेधः ब्राह्मण कर्तृक आगमन अभावः नयर्थस्य नाम निषेधस्य तत्र प्राधान्यम् अब्राह्मणः आगच्छति इति उत्तरपदेन यत्र नै भवति तत्र तु नयर्थस्य प्राधान्यं न विधेरेव प्राधान्यम् इति द्वयोः भेदः so the प्रतिषेध with nai is always of two kinds one is called paryudasa the other is called prasajya pratishetha so in paryudasa the nai is associated with a dravya not with the kriya so abrahmanaha adharmaha asatyam so anywhere you have a samasa so na something giving you the nai samasa so that is called a paryudasa whereas the prasajya pratishetha is the nishedha for the kriya for the action so अत्र किमुच्यते असमस्तनै इत्युक्ते यत्र समासः न भवति समासः नास्ति इत्यर्थः न यथा न ब्राह्मणः अब्राह्मणः इत्युक्ते समासः अब्राह्मणः समासस्य अभावे न ब्राह्मणः इत्यपि रूपं शुद्धं तदपि असमस्तं किन्तु तत् न विवक्ष्यते समास अयोग्यः प्रसज्य प्रतिषेधीयः नञ् इत्यर्थः प्रसज्य प्रतिषेधार्थे यत्र नै प्रयुज्यते तत्र क्रियया अन्वयः सो द प्रसज्य प्रतिषेध मीन्स क्रियया सह अन्वयः अतः क्रियान्वये सत्येव असमस्तस्य नन्यः साधुत्वं भवति ओके कश्चित् प्रश्नः in the first case nai is related to the karta and the second it is related to kriya the second is correct the second is related to kriya the first case need not be karta if you are saying abrahmanaha agacchati it is karta if I am saying abrahmanam pashya the brahmana is the karma so abrahmanena whatever so kimapi bhavati it is not with kriya so paryudasah kriyaya sah na bhavati dravyena bhavati prasajya pratishedah kriyaya bhavati ityarthah okay. So asamasthananya ityanena samasa ayogyah prasajya pratishedhiyah nanya ityarthah uttara padartha अन्वये अपि समास विकल्पेन पक्षे असमस्तत्वात् यथाश्रुत ग्रहण अयोगात् so यथाश्रुतं किम् असमस्त नै असमस्तः यत्र नयः समासः नास्ति सः इति श्रूयते किन्तु सः एव अर्थः नेष्यते किमर्थम् उत्तरपदार्थ अन्वये अपि यत्र उत्तरपदार्थेन अन्वयः अस्ति तत्रापि समासविकल्पेन प्रायेण सर्वेपि समासाः विभाषा इत्यधिकारे विधीयन्ते महाविभाषा इत्युच्यते अतः समासः वैकल्पिकः विग्रहवाक्यमपि भवितुमर्हति समासोऽपि भवितुमर्हति समासविकल्पेन पक्षे असमस्तत्वात् सो पर्युदास प्रतिषेध इज आल्सो पार्शियली असमस्त समासः भवति समासाभावे वाक्येनापि प्रयोगः कर्तुं शक्यते यथा न समस्तः असमस्तः इत्येव अस्ति सो तत्रापि तथैव न ब्राह्मणमानय इत्युक्ते अब्राह्मणम् आनय
न ब्राह्मणम् आनय न ब्राह्मणः अब्राह्मणः उभयत्रापि ब्राह्मणः इत्यत्रैव नयः अन्वयः अतः असमस्तः इति अर्थः यत्र समासः नास्ति इत्यर्थः न समासः यत्र न संभवति समास अयोग्यः इत्यर्थः क्रियया सह सम्बद्धत्वात् अन्येन सुबन्तेन सामर्थ्यं न भवति समासः न भवति तादृशस्य नन्यः क्रियया सह अन्वये एव साधुत्वम् एतत्तु समर्थसमासे एव. Okay, so there is an exception to this when he says asamasta nayah kriyaya anvayah samastasya nayah kriyaya anvayah nasti ityuchyate. So what they are saying, what it means is when there is samasa, nai samasa, nai samase sati uttara padarthena anvayah yatra samasah na sambhavati tatraiva kriyaya anvayah ityuchyate. But there are some samasas called asamartha samasas where nai is associated with kriya even within a samasa. Okay, samase api kriyaya saha anvayah kvachit bhavati te asamartha samasaha ityuchyante yatha asuryam pashyah rajadaraha. We saw this example somewhere earlier. Suryam na pashyanti iti darshana kriyaya anvayah. Asuryam pashyanti ityarthah na. They see something other than the surya ityarthah na. Suryam na pashyanti iti kriyaya nayah anvayah rajadaraha. So women of the antahpura, they are so protected that they do not even see the sun. Okay, so they are hidden even from the sun ityarthe prayogah. Evam ashraddha bhoji brahmanah shraddhe na bhunkte, he who will not eat in a shraddha. So केचन ब्राह्मणानां नियमः भवति श्राद्धे भोजनं न कुर्वन्ति. अश्राद्ध भोजी ब्राह्मणः इत्युक्ते कः अर्थः? श्राद्धे भोजनं न करोति इति श्राद्धे न भुङ्क्ते इति भोजनक्रियया एव अन्वयः न तु श्राद्धे. श्राद्धभिन्नं भुङ्क्ते इत्यर्थः न. सो न श्राद्धः अश्राद्धः इति अन्वयः न. श्राद्धे न भुङ्क्ते इति भोजनक्रियया अन्वयः. These are very rare cases. These are called asamartha samasas because actually samasa should not happen here. Yatha kriyaya anvayah asti ityatah subantena samarthyam nasti atah samasah na syat prayogah asti ityatah bhavati. Okay, so these are very rare cases where samase api kriyaya saha nanyah anvayah bhavati. But samanyatastu samase uttara padarthena nayah anvayah समास भिन्न स्थले क्रियया अन्वयः नन्यः भवति. संबोधनान्तं कृत्वोर्थाः कारकं प्रथमोवतिः धातु संबन्धाधिकार निष्पन्नम् असमस्तनन्य. अन्ते द्वयमस्ति. ततः पूर्वं कश्चित् प्रश्नः about the previous case. I did not understand the question, sorry. Sudhakar Mahodaya. So can you hear me? Yeah. So yeah, the question was whether the pratyayas there are differentiated, whether they are ting pratyayas or Shatrushanach question. Where? So there are two pratyayas, both are pratyayas. Which one? Sorry, I mean both. By both, which do you mean both? Okay, so so there is in Vasan Dadarsa. So one is from Shatru pratyaya, yes, and the other is ting pratyaya. Correct. So the question, I mean, but this is not differentiated here in Dhatu Sambandhe Pratyayaha Sutram. He says any pratyaya which is given in association with a dhatvartha. So here there are two dhatus, right? I mean, even the pratyaya on vasadhatu is added in relation to the drishadhatu. Okay, the drishadhatu is pradhana. We are not talking about the thing there. So the thing is already there. It is natural. Dadarsha ityatra vipratipatihi nasti. We do not have a problem with dadarsha because that is correct. Correct as in it is a bhutakalika paroksha anadyatana kriya. So naturally you have the lit pratyaya there. So there is no inconsistency with using dadarsha. The problem is with using vasanna. Because the kala there
the Vasa when Krishna resided is not Vartamana Kala. So how do you use a Vartamana Kalika Pratyaya on Vasadhatu? Iti Prashnaha. The question is with using Shatru on Vasadhatu because the Vasa Kriya is not Vartamana Kalika for now. So how do we justify that Pratyaya? Is because it is not independent, it is associated, that Pratyaya is given in association with the Darshana Kriya. You are not independently saying Vasati, giving Vartamana Kala for Vasa Kriya. So that Pratyaya is given in association with the Darshana Kriya, which is Bhutakalika. So when such a Pratyaya is given in association with a Dhatu, Anyena Dhatuna, Dhatuna ityasya Dhatvarthena Sambandhe yada Pratyaya Kriyate, Sambandham Ashritya Pratyaya Kriyate. So here you are not independently adding the Shatru to Vasadhatu, we are adding it keeping in mind or under the influence of the Darshana Kriya. So since this is Bhutakala, it will impose its own Bhutakala on the Shatru Pratyaya also. So the Shatru Pratyaya, which is normally a Vartamana Kalika Pratyaya, because of the influence of this dominant Kriya, so it also takes on the Bhutakala Artha. That is what is meant by Dhatu Sambandhe Pratyaya. Thank you. Similarly with Somayaji Bhavita. So Bhavita is fine. Putraha Bhavita, his son will be. Okay, Tatra Bhavishyat Kale Lutlakaraha Tasyati Badayaha, everything is fine. The problem is in saying Somayaji, in adding the Ini Pratyaya, because that Pratyaya is in the Bhutakala. So if when you are talking about the Bhavishyat Kala, how do you add a Bhutakalika Pratyaya? So then again, so this Pratyaya is added under the influence of the Bhavita, which is the Bhavishyat Kalika Kriya. So because of that, the dominant Kriya is always the thing. That is why I say Ting Vacha Kriyayaha Pradhanyat. Since that is the Pradhana Kriya, it imposes its Bhavishyat Kala on this Pratyaya, which is normally a Bhutakala Pratyaya. Now it is a Bhavishyat Kala because he will perform the Somayaga. He has not yet performed. Good, thanks. Yeah. So Dhatu Sambandhadhikara Nishpannam Asamastanai Tatha Yasya Cha Bhavena. Okay, so before that there is something more about the Asamastanai. Nacha Asamastananyaha Kriyanvaye Manabhavaha. Asto Asamastasya Nayaha Kriyaya eva Anvayaha Bhavati ityatra kim pramanam iti chet Natvam Pachasi Nayumam Pachataha Chaitro na Pachati Ghato na Jayate ityadau Kriyaya eva Nishedha Pratitehe. So Natvam Pachasi ityasti, Tvam na Pachasi ityarthaha Tatra Kriyaya Anvayaha. Tatra Kriyayaha eva Nishedhaha Natu Kartuhu. Okay, Natvam Pachasi Yadi Nanyaha Tvam Padarthena Anvayaha. So if you are relating Nai to Tvam, then Natvam, so not you. The person who cooks is not you. Ityarthaha bhavati. Kaharthaha vastutaha, you are not cooking. Okay, not ityasya cooking. Nishedhaha kriyaya anveti. Yadi tvam padarthena nanyaha anvayaha iti svikriyate, then tada kaha arthaha bhavati. Yaha pakam karoti saha tvam padarthaha na. So it is not you who is cooking. Somebody is cooking, but it is not you. Ityarthaha. Tarhi madhyama purushaha katham. Madhyama purushaha katham bhavati. Yushmadyupapade samanadhikarane sthaninyapi madhyamaha. Yushmat padarthena samanadhikaranyam yatra kartuhu bhavati. Kartari prayoge pratyayasya yaha arthaha karta tasya yushmat padarthena samanadhikaranyam yatra tatra madhyama purushaha bhavati. Yadi tvam padarthaha nishidhyate, the person who is cooking is not you, which means there is no samanadhikaranya between the karta given by Pachasi and you. Tatha sati madhyama purushaha eva na syat. Madhyama purushaha asti ityanena iva jnayate na ityasya tvam ityanena anvayaha na apitu Pachasi ityanena anvayaha. Evameva ataha kaha arthaha tvat kartrikasya pakasya abhavaha. Tvat kartrikaha pakaha. So atra yushmat
युष्मत् पदार्थः नाम त्वं तस्य पाकेन समानाधिकरण्यम् अस्ति पचसि इत्यनेन कर्ता बुध्यते स एव कर्ता त्वम् इत्यनेन बुध्यते तस्याः पाकक्रियायाः अभावः इति नयः क्रियया अन्वयः मध्यमपुरुषः सिद्ध्यति एवमेव न युवां पचथः युवां न पचथः you both are not cooking अत्रापि नञः क्रियया अन्वयः यदि युवाम् इत्यत्र अन्वयः तर्हि द्विवचनं कथम् so both vachana and purusha vyavastha then somebody who is cooking if you mean to say somebody other than you two is cooking as you can see there is a ekavachana there you cannot use dvivachana so the dvivachana is because of the yuvam which means na is not related to yuvam it is related to the paka kriya chaitro na pachati sarvatra purusha vachana vyavastha kada bhavati nanyah क्रियया अन्वये एव भवति युष्मत् पदार्थेन अन्वये न भवति एवं घटो न जायते the pot is not being born or being made इत्यर्थः घटो न जायते इत्यादौ क्रियायाः एव निषेध प्रतीतेः अतएव विद्यमानेऽपि घटे तादृश प्रयोगः if the pot is already ready तदापि घटो न जायते इति प्रयोगः भवति it is not being made which is it is already made इत्यर्थे तत्रापि जायते इति जनन क्रियायाः एव निषेधः न तु घटस्य तथा च घटो नास्ति इत्यत्रापि अस्तित्वाभावः एव बोध्यते घटः न अस्ति इत्युक्ते घटकर्तृकसत्तायाः अभावः घटो न जायते इत्युक्ते घटकर्तृकस्य उत्पत्तेः अभावः अतः घटो न जायते इत्यस्य शाब्दबोधः कथं घटकर्तृकया उत्पत्तिः तस्याः अभावः घटकर्तृक उत्पत्त्यभावः उत्पत्तिः इति क्रिया तस्याः निषेधः एवं घटो नास्ति इत्यत्र घटकर्तृकसत्तायाः अभावः न हि घटो न जायते नास्ति इत्यनयोः धात्वर्थभेदम् अन्तरेण अस्ति विशेषः so these two prayogas are different घटो नास्ति इति प्रयोगः कदा क्रियते घटः एव घटस्य सत्ता नास्ति there is no pot it is then that you can use घटः नास्ति whereas घटो न जायते can be used even when the pot is already in front of you okay it simply means it is not being made currently okay so उत्पत्तेः वर्तमानकालिकी उत्पत्तिः नास्ति इत्येव अर्थः घटस्तु भवितुम् अर्हति घटो नास्ति इत्यत्र तु सत्तायाः अभावः एव प्रतिपाद्यते इत्यतः these two prayogas are different so what is the difference is because the nishedha applies to the dhatvartha dhatvarthe bhedah asti na tu ghate so if the nai applies to the ghata so aghatah jayate aghatah asti ityupadetrapi ghatah nasti so something other than the ghata is there or something other than the ghata is being made so the difference the nai is related to the same thing but the prayogas are different because they are associated with different kriya nahi ghato na jayate nasti ityanayoh dhatvartha bhedam antarena dhatvarthe yah bhedah utpattihi satta iti tadvina visheshah nama bhedah nasti there is no difference other than the difference in dhatvartha and therefore the sentences being different is because the nai is associated with the dhatvartha that is the kriya and not with the padartha okay not with ghata padartha anayoh bhedah dhatvarthasya adharena iva yes Bhanu Prakash Mahoday I have to unmute yourself I guess. Yeah. Can you hear me, ma'am? Yeah. Ma'am, what is the basic difference between a pratishedha and an abhava? There is no, see, abhava and there is no difference as such between pratishedha and abhava. See, nayarthaha shat prakirtitaha, the nai itself, in general, nai we call it as pratishedha. Okay. So, and the pratishedha is of two kinds, we say paryodasa and prasajya pratishedha.
the nai itself conveys many different things. Okay, there are 6 different things which are conveyed by nai. Okay, tatsadrishyam abhavascha, there's something, and the Bhushanasara itself he covers them later. Tatsadrishyam abhavascha kimapi karika asti. So there is no the pratishedha is a general term which covers all kinds of nai. Okay, wherever we are using nai, we call it as pratishedha. Abhava is one of the meanings of nai. Say for example, when you are saying abrahmanaha agacchati, we are not talking about the abhava of brahmana, that is the absence of brahmana. We are saying brahmana bhinnaha. So the nai there, it says tatsadrishye nai. So brahmana sadrishaha, brahmana bhinnaha. Sadrishyam manushyattvena. So some man who is other than the brahmana is coming. So it is not abhava that we are talking about. Similarly, when we say na dharmaha, so dharma viruddham athava na satyam, satya viruddham ityarthaha. So there are different senses which are conveyed by nai, and abhava is one of them. Abhava means absence. So absence is one of them. So when we are talking about kriya, it is the abhava. Okay, we are not talking about the bheda there. We are not saying something other than this kriya is happening. So this kriya is not happening. So abhava is one of the meanings which is conveyed by nai. It means an absence. So there are other 5 senses. There are a total of 6 senses which he covers later in the Nayartha Prakarana. All them together are conveyed by nai or pratishedha. We even call them as pratishedha. Okay. Any other questions? Okay, so तथा च भूतले न घटः इत्यत्रापि अस्ति इति अध्याहार्यम्. भूतले न घटः इति प्रयोगः. अत्र कुत्र अन्वयः? भूतले न घटः इत्युक्ते, so do you use this when there is something, say in front of me in the bhutala there is a mobile phone? Do I say bhutale na ghatah? Because it is not a ghata which is there. So no, tatra kimuchyate? Bhutale ghatah na asti ityeva vivaksha. Ityatra api asti iti adhyaharyam. Prakarata sambandhena nayartha visheshyaka bodhe. Prakarata means visheshanata. When nayartha is visheshanata, nayartha visheshyaka bodhe. When nayartha is the visheshya and there is something else which is the visheshana for it. Prakarata sambandhena nayartha visheshyaka bodhe. Yatra nayartha vishesyam nama pradhanam bhavati tatra धातुजन्य भावनोपस्थितेः हेतुत्वस्य क्लुप्तत्वात्. धातुजन्य भावना नाम क्रिया उपस्थितिः हेतुः. अर्थात् क्रियायाः प्रतिषेधे एव नयर्थस्य प्राधान्यं भवति. अन्यत्र सर्वत्र नयर्थस्य अप्राधान्यं भवति. अतः प्रकारता संबंधेन नयर्थ विशेषक बोधे धातुजन्य भावनोपस्थितेः हेतुत्वस्य क्लुप्तत्वात्. एतत् सर्वैः अङ्गीक्रियते. क्लुप्तं नाम अङ्गीकृतम्. अत्रापि घटस्य अभावः. भूतले न घटः इत्युक्ते भूतले घटाभावः इति अभावस्य प्राधान्यं, नयर्थस्य प्राधान्यं कदा भवति? धातुजन्य भावनोपस्थितिः अस्ति चेदेव नयर्थस्य प्राधान्यम्. अतः अत्र कश्चित् धातुः अपेक्ष्यते. तेन कारणेन अस्ति इति अध्याहृत्य सत्तायाः अभावः, घटकर्तृक सत्ताभावः इति प्रतिपाद्यते. तदैव अभावस्य प्राधान्यं भवति. प्रकारता संबंधेन नयर्थ विशेषक बोधे धातुजन्य भावनोपस्थितेः हेतुत्वस्य क्लुप्तत्वात् शेषं नयर्थ निर्णये वक्ष्यते. So there is much more about nai which will be explained in the nayartha nirnaya, which is a separate chapter in the Bhushanasara. Okay, so atra bhutale na ghatah ityukte kah arthah? Bhutala adhikaranaka घटकर्तृक सत्ता भावः. So abhavaha eva pradhanah. So we are talking about the abhava of ghata in the bhutala. Bhutalah bhutalam adhikaranam घटः कर्ता तत्कर्तृक सत्तायाः अभावः. न तु भूतलाधिकरणक घटाभिन्न कर्तृक सत्ता. So सत्तायाः प्राधान्यं न.
घटभिन्नः कश्चिदस्ति इति न, घटः नास्ति नाम घटस्य अभावस्य इव प्राधान्यम्. सो यत्र नयर्थविशेष्यकबोधः तत्र धातुजन्योपस्थितिः भवेदेव इत्यतः अस्ति इति अध्याहृत्य क्रियया सहैव असमस्तस्य नञः साधुत्वम्. So he is proving that the nai is sadhu, the asamasta nai is sadhu only in association with kriya. So sambodhanantam krutvorthaha karakam prathamovatihi dhatu sambandhadhikara nishpannam asamastanañya. सप्तपदार्थाः उक्ताः तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयम् इत्यग्रे उच्यते. So he is talking about the two sutras, yasya cha bhavena bhavalakshanam and shashti chanadare. So both of these also gain their existence only in association with kriya. Okay. So tasya vishaye agrima varge pashyamah. So we will read the karikas. Any questions? With what we did today? फणिभाषितभाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते. फलव्यापारयोर्धातुराश्रयेतु तिङस्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणं. फलव्यापारयोस्तत्र फले तङ्यक्चिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम्. उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात् तस्माद्यथोचितं ज्ञेयं द्योतकत्वं यथागमम्. व्यापारो भावना सैवोत्पादना सैव च क्रिया क्रियो कर्मकतापत्तेर्न हि यत्नोऽर्थ इष्यते. किन्तु उत्पादनमेवातः कर्मवत्स्याद्यगाद्यपि कर्मकर्तर्यन्यथा तु न भवेत् तदृशेरिव. निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः. तस्मात् करोतिर्धातोः स्याद्व्याख्यानन्नत्वसौतिङाम्. पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि. किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि. किञ्च क्रियावाचकतां विना धातुत्वमेव न. सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत्पाठमात्रेण युक्तमित्याकरे स्फुटम्. धात्वर्थत्वं क्रियात्वं चेद्धातुत्वं च क्रियार्थता. अन्योन्यसंशयस्पष्टस्तस्मादस्तु यथाकरम्. अस्त्यादावपि धर्म्यंशे भाव्येस्त्येव हि भावना. अन्यत्राशेषभावात्तु सा तथा न प्रकाशते. फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः. आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः. साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना. सिद्धभावस्तु यस्तस्याः सघन्यादिनिबन्धनः. सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनञ्. तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम्. यदि पक्षेऽपि वत्यर्थः कारकञ्चनन्यादिषु अद्मेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना. अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत्कृतपूर्व्यादिषु स्थिता. कृत्वोऽर्थाः क्त्वातुमुन्वत्स्युः इति चेत् सन्ति हि क्वचित्. अतिप्रसङ्गो नोद्भाव्योऽभिधानस्य समाश्रयात्. भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनं साधुत्वं तदभावेऽपि बोधो नेह निवार्यते. श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते.